श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीमद्भागवत विरचिते सूत्रस्थानं प्रथमो अध्याय। रागादिरोगान् सततानुशक्तान् शेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतिदाजघान् यो पूर्ववेद्याय नमोऽस्तु तस्मै। आयुः कामयमानेन धर्मार्थसुखसाधनम् आयुर्वेदोपदेशेषु विधेयः परमादरः। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमजिग्रहत् सोऽश्विनोतो सहस्राक्षं सोऽत्रिपुत्रादिकान् मुनीन् ते अग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते निरे तेभ्यो अतिविप्रकीर्णेभ्यः प्रायः सारतरोच्चयः क्रियते अष्टाङ्गहृदयं न अतिसङ्क्षेपविस्तरम् कायबालग्रहोर्त्वाङ् शल्यदंष्ट्राजरावृषान् अष्टावङ्गानि तस्याहो चिकित्सायेषु संश्रिता वायुपित्तं कफश्चेति त्रयो दोषा समासतः विकृता अविकृता देहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनोऽप्यन्नाभ्यो रतो मध्योर्ध्वसंश्रया वयो अहोरात्रिपुक्तानां ते अन्तमत्यादिगाक्रमात् तेर्भवेद्विषमस्तीक्ष्णो मन्दश्चाग्निसमे समः कोष्ठक्रूरो मृदुर्मर्त्यो मध्यस्याते समेरपि शुक्रातर्वस्ते जन्मार्दो विषेणेव विषग्रिमे तेश्च तिस्रप्रकृतयो हीनमद्योत्तमा पृथक् समधातु समस्तासु श्रेष्ठा नित्याद्विदोषजा तत्र रुक्षो लघुशीतखरसूक्ष्मश्चलोनिलः पित्तं सस्नेहतीक्ष्णोष्णं लघुविस्त्रं सरं द्रवं स्निग्धः शीतो गुरुर्मन्दः श्लक्ष्णो मृत्स्नस्थिरकफः संसर्गसन्निपातश्च तद्वित्रीक्षयकोपतः रसाशृङ्गमासमेदो अस्थिमज्जा शुक्राणि धातवः सप्तदुष्यामलामूत्रशकृत्स्वेदादयोऽपि च वृद्धिसमानि सर्वेषां विपरीते विपर्ययः रसास्वादं ललवणतिक्तोष्णकषायका षड्द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहा तत्राध्यामारुतं घ्नन्ति त्रयस्तिक्तादय कफं कषायतिक्तमधुरा पीतमन्ये तु कुर्वते शमनं कोपनं स्वस्थहितं द्रव्यमिति त्रिधा उष्णशीतगुणोत्कर्षा तत्र वीर्यं द्विधा स्मृतं त्रिधा विपाकुद्रव्यस्य स्वादु अम्लकटुकात्मकः गुरुमन्दहिमस्निग्धश्लक्ष्णसान्द्रमृदुस्थिरा गुणास सूक्ष्मविशदा विंशतिः स विपर्यया कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः सम्यग् योगश्च विज्ञेयो रोगारोग्यैककारणम् रोगस्तु दोषवैषम्यं दोषसाम्यमरोगता नीचागन्तु विभागेन तत्र रोगाद्विधा स्मृता तेषां कायमनोभेदादधिष्ठानमपि द्विधा रजस्तमश्च मनसो दोषदशविदाह्युतो दर्शनस्पर्शनप्रश्ने परीक्षेत च रोगिणं रोगं निदानप्रागुपलक्षणोपशयाप्तिभिः भूमिदेहप्रभेदेन देशमाहुरिह द्विधा चाङ्गलं वातभूयिष्ठं मानुपं तु कफोल्बणं साधारणं सममलं त्रिधा भूदेशमादिशेत् क्षणादिव्याध्यवस्था च कालोपेशजयोगकृत् शोधनं शमनं चेति समसादौषधं द्विधा शरीरजानां दोषाणां क्रमेण परमौषधं बस्तिविरेकोवमनं तथा तैलघृतं मधु धीधैर्यात्मादिविज्ञानं मनोदोषशौद्धं परं विषद्रव्याण्युपस्थाता रोगीपादचतुष्टयं चिकित्सस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षस्तीर्थशास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी भिषग्वश्यो ज्ञापकः सत्त्ववानपि
सर्वौषधक्षमे देहे युनः पुंसो जितात्मनः अमर्मगो अल्पहेत्वग्ररूपरूपो अनुपद्रवः अतुल्यदुष्यदेशऋतुप्रकृतिपादसम्पदि ग्रहेषु अनुगुणेषु एकदोषमार्गो नवः सुखः शस्त्रादिसाधनकृच्छ शङ्करे च ततो गदः शेषत्वादायुषो याप्य पथ्याभ्यासाद्विपर्यये अनुक्राम एव स्याति स्थितो अत्यन्तविपर्यये औत्सुक्य मोहा अरतिक्रुद्धद्रष्टरिष्टोक्षनाशनः त्यजेदातां विषत्कूपे द्विष्टं तेषां द्विषं हीनोपकरणं व्यग्रं विधेयं गतायुषं चण्डं शोकातुरं भीरुं कृतघ्नं वेद्यमाने तन्त्रस्यास्य परं चातो वक्ष्यतेऽध्यायसङ्ग्रहः आयुष्कामदिनत्विहारोगानुत्पादनद्रवा अन्नज्ञानान्नसंरक्षा मात्रा द्रव्यरसाश्रयः दोषादिज्ञानतत्भेदचिकित्साद्वयुपक्रमा शुद्धयादिस्नेहनस्वेदरे कास्थापननावनं धूमगण्डूषदृकसेकतृप्तियन्त्रकशस्त्रकं शिराविधिशल्यविधिः शस्त्रक्षारग्निकर्मिको सूत्रस्थानमिमेध्याय स्त्रिंशत् शारीरमुच्यते गर्भावक्रान्तिद्वयापद अङ्गमर्मविभागिकं विकृतिर्दुर्तजं षष्ठं निदानं सार्वरोगिकं ज्वराश्रुकश्वासयक्षमादिमदाग्यशोतिसारिणां मूत्राघातप्रमेहाणां विद्रत्याद्युदरस्य च पाण्डुकुष्ठानिलार्तानां वाताश्रय च षोडश चिकित्सं ज्वरे रक्ते कासे श्वासे च यक्ष्मणि वमो मदात्येय अर्षसु विषिद्वो च मूत्रिते विद्रधो गुल्मजठरपाण्डुषुफविसर्पिषु कुष्ठश्वित्रानिलव्याधिवातास्त्रेषु चिकित्सितं द्वाविंशतिरिमेऽध्यायाः कल्पसिद्धिरतः परं कल्पो वमे विरेकस्य तत्सिद्धिबस्ति कल्पना सिद्धिबस्त्यापदां षष्ठो द्रव्यकल्प अत उत्तरं बालोपचारे तद्व्याधो तद्ग्रहे द्वौ च भूतगे उन्मादे अथ स्मृतिभ्रंशे द्वौ वर्त्मसु सन्धिषु दृक्तमूलैङ्गनाशीषु त्रयो द्वौ च सर्वगे कर्णनासामुखशिरो व्रणे भङ्गे भगन्धरे ग्रन्थ्यादौ क्षुद्ररोगेषु गुह्यरोगे पृथग्द्वयं विषे भुजङ्गे कीटेषु मूषकेषु रसायने चत्वारिंशो अनपत्यानामध्यायो बीजपोषणः इत्यध्यायशतं विंशं षड्भिः स्थानिरुदीरितम् इति श्रीवैद्यपतिश्रीगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां प्रथमे सूत्रस्थाने आयुष्कामियो नाम प्रथम